श्री दक्षिणामूर्ति सहस्रनाम स्तोत्रम्। श्री पार्वत्योवाच देवेश श्रोतुमिच्छामि रहस्योति रहस्यकं सुगुप्तमपि मे देव कथयस्व महेश्वर। ईश्वर उवाच रहस्याते रहस्यं च गोप्याद्गोप्यं महत्तरं न कत्रापि मया प्रोक्तं सर्वस्वमपि पार्वती। कथ्यते सारभूतं हे सर्वतं तेषु दुर्लभं तव प्रीत्यै महेशाने यभावदवधारय। पुरा कैलासशिखरे विश्वरूपो विराड्भवः दक्षिणामूर्तिरूपं तु कृत्वा वटतले स्थितः। ऋषीश्वराणादेवानां ज्ञानार्थं परमेश्वरे दक्षिणामूर्तिरूपो हि सर्वदेवस्वरूपधृत्। अवतीर्णो महेशाने सच्चिदानंद विग्रह श्रीवीरदक्षिणामूर्तिस्ततश्चैव वटाभिधः। श्रीलक्ष्मी दक्षिणामूर्तिर्मेधाख्यस्तु तुरीयकः तस्य नाम सहस्रं च वेदसाररहस्यकम्। यदेकवार पठनात् ब्रह्मवेदार्थपारगः विष्णुर्विष्णुत्वमेतेन देवादेवत्वमाप्नुयुः। यत्पकृत्पठनादेव पाण्डित्यं स्यात् चतुर्विधं त्रैलोक्यराज्यं सत्काव्यं महाश्रुते परम्परा। शापानुग्रहसामर्थ्यं पाण्डित्यं स्यात् चतुर्विधं भवत्येव महेशाने महाभाष्यादिकारकः। किं पुनर्बहुनोक्तेन ब्रह्मत्वं भवति क्षणात् एतस्मादधिका सिद्धिः ब्रह्माणं गोलकादिषु। ब्रह्माण्डगोलके याश्च या काश्चिज्जगति तले समस्त सिद्धयो देवी वाचकस्य करे स्थिता। कैवल्यं लभते योगे नाम सहस्रपाठकः श्रीमेधा दक्षिणामूर्ति नाम सहस्रकस्य च। ब्रह्मा ऋषिर्महेशाने गायत्री छन्द ईरितं देवता दक्षिणामूर्ति प्रणवो बीजमुच्यते। स्वाहा शक्तिर्महेशाने नमः कीलकविवृतं मातृका दीर्घषट्कैस्तु षडङ्गन्यास ईरितः। वटमूले महच्छिद्रं सुन्दरः परमः शिवः तरुणो मानयुक्षम्बुर्मुनयः पंडितोत्तमः इति संचिन्त्य देवस्य नाम सहस्रकं पठेत्। अस्य श्री दक्षिणामूर्ति दिव्य सहस्रनाम महामन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः श्री दक्षिणामूर्ति देवता। ओम बीजं स्वाहा शक्तिः नमः कीलकं मम श्री दक्षिणामूर्ति प्रसाद सिद्ध्यर्थे जपे विनियोगः वा अस्य श्री दक्षिणामूर्ति सहस्रनाम स्तोत्र महामन्त्रस्य गुरुरात् ऋषेः अनुष्टुप् छन्दः श्री दक्षिणामूर्तिः परमात्मा देवता। ह्रीं बीजं स्वाहा शक्तिः नमः कीलकं चतुष्षष्टि कला विद्या ज्ञान प्राप्त्यै नाम परायणे विनियोगः। ओम नमो भगवते दक्षिणामूर्तये मह्यं मेधां प्रज्ञां प्रयच्छ स्वाहा इति षडङ्गन्यासः। ध्यानं वटमूले महच्चित्रं सुन्दरः परमः शिवः तरुणो मौनयुक्षम्बुर्मुनयः पंडितोत्तमः
ॐ दक्षिणो दक्षिणामूर्तिर्दयालोर्दीनवल्लभः दीनार्तिः दीननाथो दीनबन्धुर्दयापरः दारिद्र्यशमनादेनो दीर्घो दानवनाशनः धनुजारिर्दुःखहन्ता दुष्टभूतानिषूदनः दीनार्ते हरणो दान्तो दीप्तिमान् दिव्यलोचनः दीदीप्यमानो दुर्गेशः श्रीदुर्गावरदायकः दर्शंस्तो दानरूपो दानसन्मानतोषितः दीनो दाडिमपुष्पाढ्यो दाडिमे पुष्पभूषितः ध्यन्यहृद्दुरितघ्नश्च दिशावासो दिगम्बरः दिक्पतिर्दीर्घसूत्री च दरदम्बुदलोचनः दक्षिणाप्रेमसन्तुष्टो दारिद्र्यवडवानलः दक्षिणावरदो दक्षो दक्षाध्वरविनाशकृत् दामोदरप्रियो दीर्घो दीर्घिकाजनमध्यगः धर्मोधनप्रदो ध्येयो धीमान् धैर्यविभूषितः धरणीधारको दाता धनाध्यक्षो धुरन्धरः धीधारको दिर्डीमको नग्नो नारायणो नरः नरनाथ प्रियो नाथो नदे पुलिन संस्थितः नानारूपधरो नमो नान्दे श्राद्ध प्रियो नरः नटाचार्यो नटवरो नारे मानसमोहनः नदी प्रियो नीतिधरो नानामन्त्ररहस्यवित् नारदो नाम रहितो नौकारूढो नटप्रियः परमः परमादश्च परविद्याविकर्षणः पतिः पातिथ्यसंहर्ता परमेशः पुरातनः पुराणपुरुषः पुण्यः पद्यगद्यविशारदः पद्यप्रियः पद्यहस्तः परमार्थपरायणः प्रीतः पुराणपुरुषः पुराणागमसूचकः पुराणवित्ता पापघ्नः पार्वतीशः परार्थवित् पद्मावती प्रियः प्राणः पररहस्यवित् पार्वती रमणः पेनः पीतवासः परात्परः पशुपहाररसिकः पाशे पाशुपतः प्रियः पक्षीन्द्रवाहनः प्रेतः पुत्रदः पुत्रपूजितः फणिनादः फैङ्कृतिश्च फट्कारिः फ्रेम्परायणः फ्रीं बीजजपसन्तुष्टः फ्रीङ्कारः फणिभूषितः फणिविद्यामयः फ्रैं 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 शब्दपरायणः फडस्रजपसन्तुष्टो बलिभुग्बाणभूषितः बाणपूजारतो ब्लूं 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 बीजनिरतः शुचिः भवार्णवो बालमतिः बालेषु बालभावधृत् बालप्रियो बालगतिः बलिवरदप्रियो बलि बालचन्द्रप्रियो बालो बालशब्दपरायणः ब्रह्माण्डभेदनो ब्रह्म ज्ञाने ब्रह्मणपालकः भवानी भूपतिर्भद्रो भद्रदो भद्रवाहनः भूताध्यक्षो भूतपतिः भूतभेते निवारणः भद्रङ्करो भीमगर्भो भीमसङ्गमलोलुपः भीमो भयानको भ्राता भ्रान्तो बर्कासुरप्रियः भस्मभूषो भस्मसंस्थो वैक्षकर्मपरायणः भानुभूषो भानुरूपो भवानी प्रीतिदो भवः भगेदवो भर्गवासो भर्गपूजापरायणः भावव्रतो भावरतो भावाभावविवर्जितः
भर्गो भावानन्तयुक्तो भाम्बिं शब्दपरायणः ब्राह्मीज जप सन्तुष्टो भट्टारो भद्रवाहनः भट्टारको भीमो भीमचण्डपतिर्भव भवानी जप सन्तुष्टो भवानी पूजनोत्सुकः भ्रमरो भ्रामरे युक्तो भ्रमराम्बा प्रपूजितः महादेवो महामान्यो महेशो माधवप्रियः मधुपुष्पप्रियो माध्वे मानपूजापरायणः मधुपानप्रियो मीनो मीनाक्षी नायको महान् मारदृशो मदनगनो माननीयो महोक्षगः माधवो मानरहितो म्राम्बीजा जपतोषितः मधुपानरतो माने महार्हो मोहनाश्रवित् महाताण्डव कृन्मन्त्रो मधुपूजापरायणः मूर्तिर्मुद्रा प्रियो मित्रो मित्रसन्तुष्टमानसः म्रीं म्रीं मधुमतीनाथो महादेव प्रियो मृडः यादो निधिर्यदुपतेः यतिर्यज्ञपरायणः यज्वा यागप्रियो याजी यायी भावप्रियो यमः यातायातादिरहितो यतिधर्मपरायणः यतिसद्यो यष्टिधरो यजमानप्रियो यजः यजुर्वेदप्रियो याये यमसंयमसंयुतः यमपीडाहरो युक्तिर्योगे योगेश्वरालयः यज्ञवल्क्यप्रियो योनिदोषविवर्जितः यामिनीनाथो योषेश यमवंशसमुद्भवः यक्षो यक्षप्रियो याम्यो रामो राजीवलोचनः रात्रिञ्चरो रात्रिचरो रामेशो रामपूजितः रामपूज्यो रामनाथो रत्नदो रत्नहारकः राज्यदो रामवरदो रञ्जको रतिमार्गकृत् रमणीयो रघुनाथो रघुवंशप्रवर्तकः रामानन्दप्रियो राजा राजराजेश्वरो रथः रत्नमन्दिरमध्यस्थो रत्नपूजापरायणः रत्नाकरो लक्ष्मणेशो लक्ष्मको लक्ष्मलक्षणः लक्ष्मीनाथप्रियो लाले लम्बिका योगमार्गधृत् लब्धलक्ष्यो लब्धसिद्धिर्लभ्यो लाक्षारुणेक्षणः लोलाक्षेनायको लोभे लोकनाथो लतामयः लतापूजापरो लीलो लक्षमन्त्र जपप्रियः लम्बिका मार्गनिरतो लक्षकोट्यण्डदायकः वाणीप्रियो वाममार्गो वादेवादपरायणः वीरमार्गरतो वीरो वीरचर्यापरायणः वरेण्यो वरदो वामो वाममार्गप्रवर्तकः वामदेवो वागदेशो वेणाढ्यो वेणुतत्परः विद्याप्रदो वीतिहोत्रो वीरविद्याविशारदः वर्गो वर्गप्रियो वायो वायुवेगपरायणः वार्तज्ञश्च वशीकारी वर्षिष्ठो वामहर्षकः वासिष्ठो वाक्पतिर्विद्यो वामनो वसुदो विराट् वाराही पालको वस्यो वनवासे वनप्रियः वनपतिर्वारिदारे वीरो वाराङ्गनाप्रियः वनदुर्गापतिर्वन्यः शक्तिपूजापरायणः शशाङ्कमालेः शान्तात्मा शक्तिमार्गपरायणः शरच्चन्द्रनिभः शान्तः शक्ति संशयवर्जितः शचीपते
शक्रपूज्यः शरस्तः शापवर्जितः शापानुग्राहकः शङ्खः प्रियशत्रुनिषूदनः शरीरयोगे शान्तारे शक्ता समगतः शुभः शुक्रपूज्यः शुक्रभोगे शुक्रभक्षण तत्परः शारदानायकः चारे षण्मुखः षण्मनाषडः षण्डः षडङ्गः षट्कश्च षडद्वंयाग तत्परः षडाम्नाय रहस्यज्ञः षष्ठे जपपरायणः षट्चक्रभेदनः षष्ठी नाद षड्दर्शनः प्रियः षष्ठे दोषहरः षट्कः षट्शास्त्रार्थरहस्यवित् षड्भूमिहितः षड्वर्गः षडैश्वर्यफलप्रदः षड्गुणः षण्मुखप्रेतः षष्ठे पालः षडात्मकः षट्कृत्तिका समाजस्थः षडाधारनिवाचकः षोडन्यासमयः सिन्धुः सुन्दरः सुरसुन्दरः सुराध्यक्षः सुरपतिः सुमुखः सुसमः सुरः सुभगः सर्ववित्सम्य सिद्धमार्गः प्रवर्तकः सहजानन्दजः साम सर्वशास्त्ररहस्यवित् समिद्धोमप्रियः सर्वशक्ति प्रपूजितः सुरदेवः सुदेवश्च सन्मार्गः सिद्धदर्शनः सर्ववित्साधु सर्वधर्म समन्वितः सर्वाध्यक्षः सर्वविद्या सन्मार्गसूचकोऽर्थवित् हरे हरिर्हरो हृद्यो हरो हर्षप्रदो हरे हरयोगी हे हरतो हरिबाहो हरिध्वज राधे मार्गरतो ह्रीं च हारेत वरदायक हारेत वरदोहिनो हितकृद्दुङ्कृतिर्हविः हविष्या भुग् हविष्यासि हरिद्वर्णो हरात्मकः हयेशो ह्रीङ्कृतिश्च हरिमानसतोषणः ह्राङ्कार जप सन्तुष्टो ह्रीङ्कार जप चिह्नितः हृत्कारे हरिणदृक् हलितो हरनायक हारप्रियो हाररतो हा हा शब्दपरायणः लकार वर्णभूषाढ्यो लकारेशो महामुने लकार बीजानिलयो लाल्निं मन्त्रप्रवर्तकः क्षेमङ्करि प्रियः क्षम्या क्षमाभृत्क्षणरक्षकः क्षङ्कार बीजानिलया क्षोभहित क्षोभवर्जितः क्षोभहारे क्षोभकारे क्षीं बीजक्षां स्वरूपधृत् क्षङ्कार बीजानिलया क्षमाम्बर विभूषितः क्षोणीरथः प्रियकरः क्षमापालः क्षमाकरः क्षेत्रज्ञः क्षेत्रपालश्च क्षयरोग क्षयङ्करः क्षामोदरः क्षामगात्रः क्षामरूपः क्षयोदरः अद्भुतोऽनन्तवरदः अनसूयो प्रियं वद अत्रिपुत्रोऽग्निगर्भश्च अभूतोऽनन्तविक्रमः आदिमध्यान्तरहितः अणिमादिगुणाकरः अक्षरो अष्टगुणैश्वर्य अर्हो नरः स उच्यते आदित्यश्च गुणश्चात्मा अध्यात्मा प्रीतमानसः अद्यश्चाम्रप्रियश्चाम्र आम्रपुष्प विभूषितः आम्रपुष्पप्रियः प्राण आर्ष आम्रातकेश्वरः इंगितज्ञश्च इष्टज्ञ इष्टभद्रष्टप्रदस्तथा इष्टापूर्तप्रियश्चेष्ट ईश ईश्वर वल्लभः इंकारश्चेश्वराधीना ईश तटेन्द्रवाचकः उक्षिरूकारगर्भश्च ऊकाराय नमो नमः ऊय ओहविनिर्मुक्त ऊष्मा ऊष्मा मणिस्तथा हृद्यकारे हृद्यरूपे हृद्ये प्रावर्तकेश्वर रीकार वर्णभूषाढ्य
ऋकाराय नमो नमः ऋकार गर्भो ऋकार लृं ऋङ्काराय ते नमः एकार गर्भश्चैकार एकश्चैक प्रवाचक एकंकारिश्चैककर एक प्रियतरायते एक वीरः एकपतिः ऐं ऐं शब्दपरायण ऐन्द्रप्रियश्चक्यकारे ऐं बीज जप तत्पर ओंकारश्चोंकार बीजः ओंकाराय नमो नमः ओंकारपीठनिलय ओंकारेश्वर पूजितः अंकितोत्तम वर्णश्च अंकितज्ञायते नमः कलंकाहरः कंकालः क्रूरकुक्कुटवाहनः कामिनी वल्लभः कामी काम्यार्थ कमनीयकः कलानिधिः कीर्तिनाथः कामेशे हृदयङ्गमः कामेश्वरः कामरूपः कालः कालकृपानिधि कृष्णः काले पतिः काले कृशचूडामणिः कलः केशवः केवलः कान्तः कालेशो वरदायकः कालिका सम्प्रदायज्ञः कालः कामकलात्मकः खट्वङ्गपाणिः कथितः खरशूलः खरान्तकृत् खेलनः केटकः खड्गः खड्गनाथः खगेश्वरः खेचरः केचरनाथो गणनाथः सहोदरः गाढो गहन गम्भीरो गोपालो गुर्जरो गुरो गणेशो गायको गोप्ता गायत्री वल्लभो गुणे गोमन्तो गारुडो गौरो गौरेशो गिरिशो गुहा गिरर्घर्यो गोपनीयो गोमयो गोचरो गुणः हेरम्बायुष्य रुचिरो गाणापत्यागमप्रियः घण्टाकर्णो घर्मरश्मिर्गृणिर्घण्टा प्रियो घटः घटसर्पो घोर्णितश्च गृमणिर्घृतकम्बलः घण्टादिनादरुचिरो गृणिलज्जा विवर्जिता गृणिमन्त्रजपप्रीतो घृतयो निर्घृतप्रियः घर्घरो घोरनादश्च घोरशास्त्रप्रवर्तकः घनाघनो घोषयुक्तो घेटको घेटकेश्वरः घनो घनरुचिः ग्रीं घ्रां ग्रां घ्रीं मन्त्रस्वरूपधृत् घनश्यामो घनतरो घटोत्कचो घटात्मजा गंगाधो घुर्घुरो घूको गकाराय नमो नमः डकाराख्यो डकारेशो डकाराय नमो नमः डकार बीजानिलयो णाम्णिं मन्त्रस्वरूपधृत् चतुष्षष्टि कलादाये चतुरश्चञ्चलश्चलः चक्रे चक्रश्चक्रधरः श्रीबीज जप तत्परः चण्डश्चण्डेश्वरश्चारो चक्रपाणिश्चराचरः चराचरमयश्चिन्ता मणिश्चिन्तितसारथि चण्डरश्मिश्चन्द्रमालिश्चण्डे हृदयनन्दन चक्राङ्कितश्चण्डदीप्ति प्रियश्चूडालशेखर चण्डश्चण्डालदमनः चिन्तितश्चिन्तितार्थदः चित्तार्पितश्चित्तमाये चित्रविद्यामयश्च चित् चिच्छक्तिश्चेतनश्चिन्त्य चिदाभासश्चिदात्मकः छन्दचारे छन्दगतिश्छत्रश्छत्रप्रियश्च चित् छेदकृच्छेदनश्छेदः छन्दशास्त्रविशारदः छन्दोमयश्च छन्दोज्ञश्छन्दसम्पतिरित्यपि छन्दो भेदश्छन्दनीयः छन्दश्छन्दो रहस्यवित् छत्रधारे छत्रपितश्छत्रदश्छत्रपालकः छिन्नप्रियश्छिन्नमस्तः
छिन्न मंत्र प्रसादकः छिन्न तांडव संभूतः छिन्न योगा विशारदा जाबालि पूज्यो जन्माद्यो जनिता जन्मनाशकः जपायोष्य प्रियकरो जपादाडि मरागधृत् जमलो जैनतो जन्यो जन्मभूमिर्जनप्रिया जन्माद्यश्च प्रियकरो जनिता जाजिरागधृत् जैन मार्गरतो जैनो जितक्रोधो जितेन्द्रिया जर्जज्जटो जर्जभूषी जटाधारो जटाधरः जगद्गुरुर्जगत्कारे जामात्रे वरदो जरा जीवनो जीवनाधारो ज्योतिशास्त्र विशारदा ज्योतिर्ज्योत्स्नामयो जेता जयो जन्म कृतादरा जामित्रो जैमिने पुत्रो ज्योतिशास्त्र प्रवर्तका ज्योतिर्लिंगो ज्योतिरूपो जेमोता वरदायका जितो जेता जन्मपुत्रो ज्योत्स्ना जाल प्रवर्तका जन्मादिनाशको जीवो जेवातुर्जीवनौषधं जराहरो जड्यहरो जन्मा जन्म विवर्जिता जनको जननीनाथो जीमोतो जम्बवप्रिया जपमूर्तिर्जगन्नाथो जगत्स्थावर जंगमा जारदो जारविद्जारो जठराग्नि प्रवर्तका जीर्णो जीर्णरतो जाति जातिनाथो जगन्मया जगत्प्रदो जगत्त्राता जगज्जीवन कौतुकः जंगमो जंगमाकारो जटिलश्च जगद्गुरु झीर झंझारिको झंझो झंझानुर्जरुलंदकृत् झकार बीजानिलयो झूम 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 मंत्र रूपधृत् ज्ञानेश्वरो ज्ञानगम्यो ज्ञान मार्ग परायणः ज्ञानकांडे ज्ञेयकांडे ज्ञेया ज्ञेया विवर्जितः टंकास्त्रधारे टंकार टीका टिप्पणकारक ताम टीम तुम जप संतुष्टो टिट्टिबस्टिट्टिभानना टिट्टिभानना सहित टकाराक्षर भूषितः टंकार कार्यष्ट सिद्धि रष्टमूर्त्यष्ट काष्ठः ठंकुरष्ट कुरुष्ठष्ट ठम ठे बीज परायण ठाम ठेम ठुम जप योगाड्यो डामरो डाकिने प्रिया डाकिने नायको डाडे डूम डूम शब्द परायण डकारात्मा डामरश्च डामरे शक्ति रंजितः डाकारो डंकरो डाम डिम डिंडिवादन तत्पर डकाराड्यो डंकहीनो डामरे वादन प्रिया डांकृते डंपते डाम डेम डूम डैम डम शब्द तत्पर डोडि भूषण भूषाढ्यो ढीम ढीम पालो ढपारज णकार कोंडलो नाडे वर्ग प्राणो णनाद्रिभु णकार पंजरीशाय नाम्णिम णुम्णं प्रवर्तक तरुषस्तरु मध्यस्थ तर्वन्तस्तरु मध्यगः तारकस्तारतम्यश्च तारनाथः सनातनः तरुणस्ताम्रचूडश्च तमिश्रानायकस्तमे तोतस्त्री पतगस्तीव्रवेगस्त्री शब्दकृत् तारे मतस्तालधरः तपशीलस्त्रपाकरः तंत्रमार्गरतस्तंत्रस्तांत्रिकस्तांत्रिकोत्तमः तुषाराचल मध्यस्थ तुषारवरभूषितः तुरस्तुम्बी फलप्राणस् तुलजापुरनायक तीव्रयष्टेकरस्तीव्रस् तुर्णदुर्ग समाजगः त्रिवर्गयज्ञस्कित्रये त्र्यंबकस्त्रिपुरान्तकः त्रिपुरान्तक संहारस्त्रिधामस्त्रितृतीयकः त्रिलोकमुद्रिकाभूषः त्रिपञ्चन्यास संयुतः त्रिसुगन्धिस्त्रिमूर्तिर्त्रिगुणस्त्रिगुणसारते त्रयीमयश्च त्रिगुणः त्रिपादश्च त्रिहस्तकः
तन्त्ररूपस्त्रिकोणेशस्त्रिकालयज्ञस्त्रयीमया त्रिसन्ध्यश्च त्रिकालश्च ताम्रपर्णे जलप्रिया तोमरस्तु मूलस्थूला स्थूलपुरुषरूपधृत् तत्तन्त्री तन्त्रतन्त्री तृतीयस्तरुशेखर तरुणेन्दोशिखस्तालस्तीर्थस्नातस्त्रिशेखर त्रिजोजेशस्त्रिस्वरूपास्त्रिशब्दपरायणा तारनायकभूषश्च तरुवादनचञ्चला तिष्कस्त्रीराशिकस्त्र्यक्ष तरुणस्ताटवाहना तृतीयस्तारकस्तम्भ स्तम्भमध्यगतः स्थिरा तत्त्वरूपस्थलस्तालस्तान्त्रिकस्तन्त्रभूषणा तथ्यस्तुतिमयः स्थूलः स्थूलबुद्धिस्त्रपाकरः तुष्टस्तुतिमयः स्तोता स्तोत्रप्रीतस्तुतीडितः त्रिराशिश्च त्रिबन्धुश्च त्रिप्रस्तारस्त्रिधागति त्रिकालेशस्त्रिकालज्ञ त्रिजन्मा च त्रिमेखला त्रिदोषश्च त्रिवर्गश्च त्रैराशिकफलप्रदा तन्त्रसिद्धस्तन्त्ररतस्तन्त्रस्तन्त्रफलप्रदा त्रिपुरारिस्त्रिमधुरस्त्री शक्तिस्त्रीकतत्त्वधृत् तीर्थप्रीतस्तीर्थरतस्तीर्थोदानपरायणा त्रयक्लेशतन्त्रणेशा तीर्थश्राद्धफलप्रदा तीर्थभूमिरतस्तीर्थस्तित्तिडे फलभोजनः तित्तिडे फलभूषाढ्या ताम्रनेत्रविभूषितः तक्षस्तोत्रपाठप्रीतः स्तोत्रमयस्तुतिप्रिया स्तवराजा जपप्राणः स्तवराजा जपप्रिया तैलस्तिलमनास्तैल पक्वान्न प्रेतमानस तैलाभिषेकसन्तुष्ट तैलचर्वण तत्परः तैलाहारप्रियः प्राणः तिलमोदकतोषणः तिलपृष्टान्नभोजे च तिलपर्वतरूपधृत् ठकारकूटनिलयः थैरे थै शब्दतत्परः थिमा थेमा थिमारूपः थै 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 नाट्यनायकः स्थाणुरूपो महेशाने प्रोक्तनाम सहस्रकं गोप्यद्गोप्यं महेशाने सारत्सारतरं परं ज्ञानकैवल्यनामाख्यं नाम सहस्रकं शिवे यः पठेत् प्रयतो भूत्वा भस्मभूषितविग्रह रुद्राक्षमूलाभरणो भक्तिमान् जप तत्परः सहस्रनाम प्रपठेत् ज्ञानकैवल्यकाभिदं सर्वसिद्धिमवाप्नोति साक्षात्कारं च विन्दति तत्त्वमुद्रां वामकरे कृत्वा नाम सहस्रकं प्रपठेत् पञ्चसहस्रं पुरश्चरणमुच्यते शिवनाम्ना जातभावो वाङ्मनः कायकर्मभिः शिवोऽहमिति वैध्यायन् नाम सहस्रकं पठेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् विद्यार्थी लभते विद्याम् अभीष्टं लभते तथा अभीष्टं लभते तथा अभीष्टं लभते तथा इति चिदंबर नटन तंत्रतः श्री दक्षिणामूर्ति सहस्रनाम स्तोत्रम संपूर्णम्।